कः क्लेशः इत्युक्ते पर्यनिति इत्यत्रापि नत्वं प्राप्नोति। पर्यनिति इदानीं प्राणिति इत्यत्र प्रा इति उपसर्गः स्वीकृतः, पर्यनिति इत्यत्र परि इति उपसर्गः स्वीकृतः। परि अन्नु लट् परि अन्नुति इदानीं परि अनिति इति अस्ति। इदानीं परि अनिति इत्यावस्थायाम् अत्र उपसर्गः परि इति, अत्र निमित्तं रेफः, परि इत्यत्र रेफः, तदनन्तरं विद्यमानः अनुधातुः अनिति इत्यत्र अनुधातुः, तत्र अवयवस्य अनुधातुः अवयवस्य नकारस्य मूर्धन्यादेशः प्राप्नोति। प्राप्नोति प्राणिति इत्यत्र यथा मूर्धन्यादेशः तद्वत् पर्यनिति इत्यत्रापि मूर्धन्यादेशः प्राप्नोति। स्पष्टं वा? केषाञ्चन मते पर्यनिति इत्येव इष्टं, तत्र मूर्धन्यनकारः नैव इष्टः। अतः अत्र किम् उपायः कथं चिन्तितः इत्युक्ते अन्तेः इति सूत्र अनन्तरम् अन्तः इति किञ्चित् सूत्रमस्ति। इदानीम् अन्तः इति पृथक् सूत्रमिति न स्वीकुर्मः, अन्तेरन्तः इति एकमेव सूत्रं स्वीकुर्मः। कुत्र वारणाय इत्युक्ते पर्यनिति इत्यत्र मूर्धन्यनकारवारणाय। पर्यनिति इत्यत्र मूर्धन्यनकारः प्राप्नोति। कदा प्राप्नोति? उपसर्गः प्रा इति उपसर्गः, तदनन्तरम् अनुधातुः, तस्य अवयवस्य नकारस्य उपसर्गस्थानिमित्तात् परस्य अनुधातोः नकारस्य मूर्धन्यादेशः भवति इत्यर्थः स्वीक्रियते। तर्हि प्राणिति इत्यत्र यथा मूर्धन्यादेशः सिद्धः, एवं पर्यनिति इत्यत्रापि प्राप्नोति। अतः अत्र वारणाय अन्तेरन्तः इति एकमेव सूत्रमिति अङ्गीकर्तव्यम्। इदानीम् अनितेरन्तः इति एकमेव सूत्रमिति अङ्गीक्रियते, तदा इदानीम् अत्र वार्यते। कथं वार्यते इत्युक्ते अन्तशब्दस्य अत्र प्रयुक्ते अस्मिन् पक्षे सामीप्यम् इत्यर्थः। सामीप्यम् इत्यर्थः। तेन किं लभ्यते? उपसर्गात् परः अनितेः समीपस्थः यः नकारः तस्य मूर्धन्यादेशः भवति इत्यर्थः लभ्यते। उपसर्गस्थानिमित्तात् परः अनुधातोः सम्बन्धी नकारः समीपस्थः कस्य सामीप्यम् इत्युक्ते रेफस्य सामीप्यम्। उपसर्गे विद्यमानः निमित्तं रेफः, तेन रेफेण सामीप्यम् अपेक्षितम्। एवम् उच्यते। तर्हि प्राणिति इत्यत्र पकारानन्तरं रेफः, रेफ अनन्तरं दीर्घ आकारः, अनन्तरं दन्त्यनकारः। इदानीं सामीप्यम् एवम् अत्र अस्ति। एकेन वर्णेन व्यवधानेन सामीप्यम् अत्र अस्ति प्राणिति इत्यत्र। इदानीं पर्यनिति इत्यत्र किं? परि अनति। परि अनति इत्यत्र परि इत्यत्र इकारस्य स्थाने यणादेशः, तेन पर् यु अनति इत्यस्ति। इदानीं पर् यु अनति इत्यत्र अत्राक् उपसर्गः परि उपसर्गः, तत्र निमित्तं रेफः पर् इत्यत्र विद्यमानः रेफः। इदानीं तस्य सामीप्यं नकारस्य नास्ति, मध्ये वर्णद्वय व्यवधानस्य सत्त्वात्। पर् यु अन इत्यस्ति। यकारेण अकारेण च नाम धातुसम्बन्धि अकारेण उपसर्गसम्बन्धि यकारेण च व्यवधानमस्ति। इदानीं सूत्रे अनितेरन्तः इत्युक्तमिति कृत्वा यत्र एकेन वर्णेन सामीप्यं एकेन वर्णेन व्यवधानेन सामीप्यं यत्र वर्तते तत्रैव मूर्धन्यादेशः भवति इति वक्तुं शक्यते। यत्र वर्णद्वयेन व्यवधानं वर्तते तत्र मूर्धन्यादेशः न भवति इति वक्तुं शक्यते। पर्यनिति इत्यत्र वर्णद्वयेन व्यवधानमस्ति इति कृत्वा तत्र मूर्धन्यादेशः वार्यते। एतावत्पर्यन्तम्।